भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षम् महित्वा उपस्थेते देव्यलिहेऽग्निमन्नादमन्नाद्यायादधे आयङ्गोः पृश्निरक्रमेण समन्मातरम् पुनः पितरम् च प्रयन्त्सुवः त्रिपुंशद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपादत्यन्तश्चलति रोचना व्यख्यन्महिषः सुवः यत्त्वा क्रुद्धः परोपमन्युनायतमर्त्या सुकल्पमग्ने तत्तव पुनस्तोद्दीपयामसे यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मनोज्योतिर्जुषतामाज्यम् विच्छिन्नै यज्ञपुंसमिनम् दधातु बृहस्पतिस्तनुता विमन्दो विश्वे देवा इह मादयन्ताम् सप्तते अग्ने समिधः सप्त जिह्वाः सप्तर्षयः सप्तधामप्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तजो देवा पृणस्वाघृतेन पुनरोर्जा निवर्तस्व पुनरग्न इषायुषा पुनर्नः पाहि विश्वतः सह रय्या निवर्तस्वाग्रे पिम्बस्वधारया विश्वप्स्या विश्वतस्तरे लेकः स लेकः सुलेकस्तेन आदित्या आज्यन्नुषाणाभियन्तु केतः स केतः सुकेतस्तेन आदित्या आज्यन्नुषाणाभियन्तु विवस्वागुम् अदितिर्देव ज्योतिः